श्रीगुरुभ्यो नमः। कटाक्षशतकम्। मोहान्धकारनिवहं विनिहन्तु मीडे मूकात्मनामपि महाकवितावदान्यान् श्रीकाञ्चिदेश शिशिरीकृति जागरूकान् एकाम्रनाथ तरुणी करुणावलोकान् मातर्जयन्ति ममताग्रह मोक्षणानि माहेन्द्र नीलरुचि शिक्षण दक्षिणानि कामाक्षि कल्पित जगत्त्रय रक्षणानि त्वद्वीक्षणानि वरदान विचक्षणानि आनङ्गतन्त्र विधिदर्शित कौशलानाम् आनन्दमन्द परिपूर्णित मन्धराणाम् तारल्यम् अम्ब तव ताडित कर्णसीम्नाम् कामाक्षि खेलति कटाक्ष निरीक्षणानाम् कल्लोलितेन करुणारसवेल्लितेन कल्माषितेन कमनीय मृदुस्मितेन माम् अंचितेन तव किञ्चन कुञ्चितेन कामाक्षितेन शिशिरीकुरु वीक्षितेन साहाय्यकम् गतवती मुहुरर्जुनस्य मन्दस्मितस्य परितोषित भीमचेताः कामाक्षि पाण्डव च मूरिव तावकीना कर्णान्तिकम् चलति हन्त कटाक्षलक्ष्मीः अस्तम् क्षणान्नयतु मे परितापसूर्यम् आनन्दचन्द्रम् असमानयताम् प्रकाशम् कालान्धकार सुषमाम् कलयन् दिगन्ते कामाक्षि कोमलकटाक्ष निशागमस्ते ताडङ्कमौक्तिकरुचाङ्कुर दन्तकान्तिः कारुण्यहस्तिपशिखामणिनाधिरूढः उन्मूलयत्वशुभपातपम् अस्मदीयम् कामाक्षि तावक कटाक्षमतम् गजेन्द्रः छायाभरेण जगताम् परितापहारी ताटङ्करत्नमणितल्लज पल्लवश्रीः कारुण्यनाम विकिरन् मकरन्दजालम् कामाक्षि राजति कटाक्ष सुरद्रुमस्ते सूर्याश्रय प्रणयिनी मणिकुण्डलांशु लौहित्य कोकनद कानन माननीया यान्ति तव स्मरहरानन कान्ति सिन्धुम् कामाक्षि राजति कटाक्ष कलिन्द कन्या प्राप्नोति यम् सुकृतिनम् तव पक्षपातात् कामाक्षि वीक्षण विलास कला पुरन्ध्री सद्यस्तमेव किल मुक्तिवधूर्वृणीते तस्मान्नितान्तमनयोः इदमैकमत्यम् यान्ति सदैव मरुताम् अनुकूलभावम् भ्रूवल्लि शक्रधनुरुल्लसितारसार्द्रा कामाक्षि कौतुकतरङ्गित नीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमये तपनात्मजेव गङ्गाधरो रसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्षरुचिच्छटाते संस्कारदः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियाम् उपभोगयोग्यान् कल्याणसुक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेकः चाञ्चल्यमेव नियतम् कलयन् प्रकृत्या मालिन्यभूः श्रुतिपथाक्रमजागरूकः कैवल्यमेव किमु कल्पयतेन तानाम् कामाक्षि चित्रम् अपि ते करुणाकटाक्षः संजीवने जननि चूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रह चेष्टितस्य कामाक्षि वीक्षणकला परम् औषधम् ते नीलोऽपि रागमधिकम् जनयन् पुरारेः
लोलोऽपि भक्तिम् अधिगाम् दृढयन्नराणाम् वक्रोऽपि देवि नमताम् समताम् वितन्वन् कामाक्षि नृत्यतु मयि त्वतपाङ्गपातः कामद्रुहो हृदय यन्त्रण जागरूका कामाक्षि चञ्चल दृकञ्चल मेखला ते आश्चर्यमम्ब भजताम् झटिति स्वकीय सम्पर्क एव विधुनोति समस्तबन्धान् कुण्ढीकरोतु विपदम् मम कुञ्चितभ्रू चापाञ्छितश्रित विदेह भवानुरागः रक्षोपकारमनिशम् जनयन् जगत्याम् कामाक्षि राम इव ते करुणाकटाक्षः श्रीकामकोटि शिवलोचन शोषितस्य शृङ्गारबीज विभवस्य पुनः प्ररोहे प्रेमाम्भसार्द्रम् अचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवल दृष्टिपातम् माहात्म्यशेवधिरसौ तव दुर्विलङ्घ्य संसार विन्ध्यगिरिकुण्ठन केलिचुञ्चुः धैर्याम्बुधिम् पशुपतेः चुलकीकरोति कामाक्षि वीक्षण विजृम्भण कुम्भजन्मा पीयूष वर्ष शिशिरा स्फुटदुत्पल श्रीमैत्री निसर्ग मथुरा कृततारकाप्तिः कामाक्षि संश्रितवती वपुरष्टमूर्तेः ज्योत्स्नायते भगवती त्वतपाङ्गमाला अम्ब स्मर प्रतिभटस्य वपुर्मनोज्ञम् अम्भोजकाननम् इवाञ्छित कण्टकाभम् भृङ्गीव चुम्बति सदैव सपक्षपाता कामाक्षि कोमलरुचिः त्वतपाङ्गमाला केशप्रभापटलनीलवितानजाले कामाक्षि कुण्डलमणिच्छवि दीपशोभे शङ्के कटाक्षरुचिरङ्गतले कृपाख्या शैलूषकी नटति शङ्करवल्लभे ते अत्यन्तशीतलमतन्द्रयतु क्षणार्धम् अस्तोकविभ्रमम् अनङ्गविलासकन्दम् अल्पस्मिदादृतम् अपारकृपाप्रवाहम् अक्षिप्ररोहम् अचिरान्मयि कामकोटी मन्दाक्षरागतरलीकृति पारतन्त्र्यात् कामाक्षि मन्धरतराम् त्वतपाङ्गडोला आरुह्य मन्दम् अतिकौतुकशालि चक्षुः आनन्दमेति मुहुरर्धशशाङ्कमौलेः त्रय्यम्पकम् त्रिपुरसुन्दरि हर्म्यभूमिः अङ्गम् विहार सरसि करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षण भूभृतस्ते वागीश्वरी सहचरी नियमेन लक्ष्मीः भ्रूवल्लरी वशकरी भुवनानि गेहम् रूपम् त्रिलोकनयनामृतमम्ब तेषाम् कामाक्षि येषु तव वीक्षण पारतन्त्री माहेश्वरम् झटिति मानसमीनमम्ब कामाक्षि धैर्य जलधौ नितराम् निमग्नम् जालेन शृङ्खलयति त्वतपाङ्गनाम्ना विस्तारितेन विषमायुधदाशकोऽसौ उन्मध्यबोध कमलाकरम् अम्बजाड्य स्तम्भेरमम् मम मनो विपिने भ्रमन्तम् कुण्ठीकुरुष्व तरसा कुटिलाग्रसीम्ना कामाक्षि तावक कटाक्ष महाङ्कुशेन उद्वेलितस्तबकितैः ललितैर्विलासैः उत्थाय देवि तव गाढकटाक्षकुञ्जात् दूरम् पलाययतु मोहमृगीकुलम् मे कामाक्षि सत्वरम् अनुग्रह केसरीन्द्रः स्नेहादृता वितलितोत्पल कान्तिचोराम् जेतारमेव जगदीश्वरि जेतु कामः मानोद्धतो मकरकेतुरसौ धुनीते
कामाक्षि तावककटाक्षकृपाणवल्लीम् श्रौतीं व्रजन् अपि सदा सरणिम् मुनीनाम् कामाक्षि सन्ततमपि स्मृति मार्गगामी कौटिल्यमम्ब कथमस्थिरतां च धत्ते चौर्यं च पङ्कजरुचां त्वतपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेव नीलोत्पलं निजसमीपनिवासलोलम् प्रीत्यैव पाठयति वीक्षणदेशिकेन्द्रः कामाक्षि किं नु तव कालिमसम्प्रदायम् भ्रान्त्वा मुहुस्तभगितस्मितभेन राशौ कामाक्षि वक्त्ररुचि सञ्चय वारिराशौ आनन्दति त्रिपुरमर्दन नेत्रलक्ष्मीः आलम्ब्य देवि तव मन्दमपाङ्गसेतुम् श्यामा तव त्रिपुरसुन्दरि लोचनश्रीः कामाक्षि कन्दलितमेदुरतारकान्तिः ज्योत्स्नावती स्मितरुचापि कथं तनोति स्पर्धामहो कुवलयैश्च तथा चकोरैः कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्य सरणिं समुपैति कान्त्या निःशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्रिनेत्रसुलभं तुहिनाद्रिकन्ये धूमाङ्कुरो मकरकेतन पावकस्य कामाक्षि नेत्ररुचि नीलिमचातुरीते अत्यन्तमद्भुतमिदं नयनत्रयस्य हर्षोदयं जनयते हरिणाङ्कमौलेः आरम्भलेश समये तव वीक्षणस्य कामाक्षि मूकमपि वीक्षणमात्र नम्रम् सर्वज्ञता सकललोकसमक्षमेव कीर्तिः स्वयं वर्णमाल्यवती वृणीते कालाम्बुवाह इव ते परितापहारी कामाक्षि पुष्करमदः कुरुते कटाक्षः पूर्वः परं क्षणरुचा समुपैति मैत्रीम् अन्यस्तु सन्ततरुचिं प्रकटीकरोति सूक्ष्मेऽपि दुर्गमतरेऽपि गुरुप्रसाद साहाय्यकेन विचरन् अपवर्गमार्गे संसारपङ्कनिजये न पतत्यमुं ते कामाक्षि गाढम् अवलम्ब्य कटाक्षयष्टिम् कामाक्षि सन्ततमसौ हरिनीलरत्नस्तम्भे कटाक्षरुचिपुञ्ज मये भवत्याः बद्धोऽभिभक्तिनिकलैर् मम चित्तहस्ति स्तम्भं च बन्धमपि मुञ्चति हन्तचित्रम् कामाक्षि काष्ण्यमपि सन्ततम् अञ्जनं च बिभ्रन्निसर्गतरलोऽपि भवत्कटाक्षः वैमल्यम् अन्वहम् अनञ्जनतां च भूयः स्थैर्यं च भक्तहृदयाय कथं ददाति मन्दस्मितस्तबकितं मणिकुण्डलांशु स्तोमप्रवालरुचिरं शिशिरीकृताशम् कामाक्षि राजति कटाक्षरुचेः कदम्बम् उद्यानमम्ब करुणा हरिणेक्षणायाः कामाक्षि तावक कटाक्ष महेन्द्रनीलः सिंहासनम् श्रितवतो मकरध्वजस्य साम्राज्यमङ्गलविधौ मणिकुण्टलश्रीः नीराजनोत्सवतरङ्गितदीपमाला मातः क्षणं स्नपय मां तव वीक्षितेन मन्दाक्षितेन सूचनैरपरोक्षितेन कामाक्षि कर्म तिमिरोत्कर भास्करेण श्रेयस्करेण मधुबद्युतितस्करेण प्रेमापगापयसि मज्जनम् आरचय्य युक्तः स्मितांशुकृतभस्म विलेपनेन कामाक्षि कुण्डलमणिद्युतिभिर्जडालः श्रीकण्ठमेव भजते तव दृष्टिपातः
कैवल्यदाय करुणारस किङ्कराय कामाक्षि कन्दलित विभ्रम शङ्कराय आलोकनाय तव भक्त शिवङ्कराय मातर्नमोऽस्तु परतन्त्रित शङ्कराय साम्राज्यमङ्गलविदौ मकरध्वजस्य लोलालकालिकृततोरणमाल्यशोभे कामेश्वरी प्रचलदुत्पलवैजयन्ती चातुर्यमेति तव चञ्चलदृष्टिपातः मार्गेण मञ्जुकचकान्तितमोवृतेन मन्दायमानगमनामदनातुरासौ कामाक्षि दृष्टिरायते तव शङ्कराय सङ्केतभूमिम् अचिरात् अभिसारिकेव व्रीडानुवृत्तिरमणीकृत साहचर्या शैवालिताङ्गलरुचा शशिशेखरस्य कामाक्षि कान्ति सरसीं त्वतपाङ्कलक्ष्मीः मन्दं समाश्रयति मज्जनखेलनाय काषायमंशुकमिव प्रकटं दधानो माणिक्यकुण्डलरुचिं ममता विरोधी श्रुत्यन्तसीमनिरतः सुतरां चकास्ति कामाक्षि तावककटाक्षयतीश्वरोऽसौ पाषाण एव हरिनीलमणिर्दिनेषु प्रम्लानतां कुवलयं प्रकटीकरोति नैमित्तिको जलतमे च किमाततस्ते कामाक्षि शून्यमुपमानमपाङ्कलक्ष्म्याः शृङ्गारविभ्रमवती सुतरां सलज्जा नासाग्रमौक्तिकरुचा कृतमन्दहासा श्यामा कटाक्ष सुषमा तव युक्तमेतत् कामाक्षि चुम्बति दिगम्बर वक्त्रबिम्बम् नीलोत्पलेन मधुपेन च दृष्टिपातः कामाक्षि तुल्य इति ते कथम् आमनन्ति शैत्येन निन्दति यदन्वहम् इन्दुपादान् पाथोरुहेण यदसौ कलहायते च ओष्टप्रभापटलविद्रुममुद्रिते ते भ्रूवल्लिवीचि सुभगे मुखकान्तिसिन्धौ कामाक्षि वारि भरपूरणलम्बमान कालाम्बुवाह सरणिं लभते कटाक्षः मन्दस्मितैर्धवलिता मणिकुण्डलांशु सम्पर्कलोहितरुचिः त्वतपाङ्गधारा कामाक्षि मल्लिकुसुमैः नवपल्लवैश्च नीलोत्पलैश्च रचितेव विभाति माला कामाक्षि शीतलकृपारस निर्झराम्बः सम्पर्कपक्ष्मलरुचिः त्वतपाङ्गमाला गोभिः सता पुररिपोः अभिलक्ष्यमाणा दूर्वाकदम्बगविडम्बनम् आतनोति हृत्पङ्कजम् मम विकासयतु प्रमुष्णन् उल्लासमुत्पलरुचेः तमसाम् निरोद्धा दोषानुषङ्गजडताम् जगताम् धुनानः कामाक्षि वीक्षणविलास दिनोदयस्ते चक्षुर्विमोहयति चन्द्रविभूषणस्य कामाक्षि तावककटाक्षतमः प्ररोहः प्रत्यङ्मुखम् तु नयनम् स्तिमितम् मुनीनाम् प्राकाश्यमेव नयतीति परम् विचित्रम् कामाक्षि वीक्षणरुचायुधि निर्जितम् ते नीलोत्पलम् निरवशेषगदाभिमानम् आगत्य तत्परिसरम् श्रवणावतम् सव्याजेन नूनमभयार्तनम् आतनोति आश्चर्यम् अम्बवदनाभ्युदयावलम्बः कामाक्षि चञ्चल निरीक्षण विभ्रमस्ते धैर्यम् विधूय तनुते हृदि रागबन्धम् शम्भोस्तदेव विपरीततया मुनीनाम् जन्तोः सकृत्प्रणमतो जगदीड्यताम् च तेजस्विताम् च निशिताम् च मतिम् सभायाम् कामाक्षि माक्षि गझरीमिव वैखरीम् च लक्ष्मीम् च पक्ष्मलयति क्षणवीक्षणम् ते
कादम्बिनी किमयतेन जलानुषङ्गम् भृङ्गावली किमुररी कुरुतेन पद्मम् किं वा कलिन्दतनया सहतेन भङ्गम् कामाक्षि निश्चयपदम् न तवाक्षि लक्ष्मीः काकोलपावकतृणीकरणेऽपि दक्षः कामाक्षि बालकसुधाकरशेखरस्य अत्यन्तशीतलतमोऽपि अनुपारतं ते चित्तं विमोहयति चित्रमयं कटाक्षः कार्पण्यपूरपरिवर्धितम् अम्बमोह कन्दोद्गतं भवमयं विषपातपं मे तुङ्गं छिनत्तु तुहिनाद्रिसुते भवत्याः काञ्चीपुरेश्वरि कटाक्षकुठारधारा कामाक्षि घोर भवरोग चिकित्सनार्थम् अभ्यर्थ्य देशिक कटाक्ष भिषक् प्रसादात् तत्रापि देवि लभते सुकृती कथा चेत् अन्यस्य दुर्लभम् अपाङ्गमहौषधम् ते कामाक्षि देशिक कृपाङ्कुरम् आश्रयन्तः नानातपो नियमनाशितपाशबन्धाः वासालयम् तव कटाक्षम् अमुम् महान्तः लब्ध्वा सुखम् समधियो विचरन्ति लोके साकूत संलपित गर्भित मुग्धहासम् व्रीडानुराग सहचारि विलोकनम् ते कामाक्षि काम परिपन्थिनि मारवीर साम्राज्य विभ्रमदशाम् सफलीकरोति कामाक्षि विभ्रमबलैकनिधिर्विधाय भ्रुवल्लि चापकुटिलीकृतिमेव चित्रम् स्वाधीनताम् तव निनाय शशाङ्कमौलेः अङ्गार्धराज्यसुखलाभम् अपाङ्गवीरः कामाङ्कुरैकनिलयस्तव दृष्टिपातः कामाक्षि भक्तमनसाम् प्रददातु कामान् रागान्वितः स्वयमपि प्रकटीकरोति वैराग्यमेव कथम् एष महामुनीनाम् कालाम्बुवाहनिवहैः कलहायते ते कामाक्षि कालिममदेन सदा कटाक्षः चित्रम् तथापि नितराम् अमुमेव दृष्ट्वा सोत्कण्ठ एव रमते किल नीलकण्ठः कामाक्षि मन्मथरिपुम् प्रतिमारताप मोहान्धकार जलद आगमनेन नृत्यन् दुष्कर्म कञ्चुकिकुलम् कबलीकरोतु व्यामिश्रमे च करुचिः त्वदपाङ्गकेकी कामाक्षि मन्मथरिपोः अवलोकनेषु कान्तम् पयोजमिव तावकम् अक्षिपातम् प्रेमागमो दिवसवत् विकचीकरोति लज्जाभरो रचनिवत् मुकुलीकरोति मूको विरिञ्जति परम् पुरुषः कुरूपः कन्दर्पति त्रिदश राजति किम् पचानः कामाक्षि केवलमुपक्रमकाल एव लीलातरङ्गितकटाक्षरुचः क्षणम् ते नीलालकामधुकरन्ति मनोज्ञनासा मुक्तारुचः प्रकटकन्दबिसाङ्कुरन्ति कारुण्यम् अम्बमकरन्दति कामकोटि मन्ये ततः कमलमेव विलोकनम् ते आकाङ्क्ष्यमाण फलदान विचक्षणायाः कामाक्षि तावक कटाक्षक कामधेनोः सम्पर्क एव कथम् अम्ब विमुक्तपाशबन्धा स्फुटम् तनुभृतः पशुताम् त्यजन्ति संसार घर्म परिताप जुषाम् नराणाम् कामाक्षि शीतलतराणि तवेक्षितानि चन्द्रातपन्ति घनचन्दन कर्दमन्ति मुक्ता गुणन्ति हिमवारि निषेचनन्ति प्रेमाम्बुराशि सतत स्नपितानि चित्रम् कामाक्षि तावक कटाक्ष निरीक्षणानि सन्धुक्षयन्ति मुहुरिन्धन राशिरीत्या मारद्रुहो मनसि मन्मथ चित्रभानुम्
कालाञ्जनप्रतिभटम् कमनीयकान्त्या कन्दर्पतन्त्रकलया कलितानुभावम् काञ्चीविहाररसिके कलुषार्तिचोरम् कल्लोलयस्व मयि ते करुणाकटाक्षम् क्रान्तेन मन्मथमदेन विमोह्यमान स्वान्तेन चूततरुमूलगतस्य पुंसः कान्तेन किञ्चिदवलोकय लोचनस्य प्रान्तेन माम् जननि काञ्चीपुरी विभूषे कामाक्षि केऽपि सूचनाः त्वदपाङ्गसङ्गे कण्ठेन कन्दलितकालिमसम्प्रदायाः उत्तंसकल्पितचकोर कुटुम्बपोषा नक्तम् दिव प्रसव भूनयना भवन्ति नीलोत्पलप्रसवकान्तिनिदर्शनेन कारुण्यविभ्रमजुषा तव वीक्षणेन कामाक्षि कर्म जलतेः कलशीसुतेन पाशत्रयाद्वयममी परिमोचनीयाः अत्यन्तचञ्चलम् अकृत्रिमम् अञ्जनम् किम् झङ्कारभङ्गिरहिता किमु भृङ्गमाला धूमाङ्कुरः किमु हुताशनसङ्गहीनः कामाक्षि नेत्ररुचि नीलिमकन्दलीते कामाक्षि नित्यमयमञ्जलिरस्तु मुक्तिबीजाय विभ्रम मदोदय घूर्णिताय कन्दर्पदर्प पुनरुद्भव सिद्धिदाय कल्याणदाय तव देवि दृगञ्चलाय दर्पाङ्कुरो मकरकेतन विभ्रमाणाम् निन्दाङ्कुरो विदलितोत्पलचातुरीणाम् दीपाङ्कुरो भवतमिश्र कदम्बकानाम् कामाक्षि पालयतु माम् त्वदपाङ्गपातः कैवल्य दिव्यमणिरोहण पर्वतेभ्यः कारुण्य निर्झरपयः कृतमज्जनेभ्यः कामाक्षि किङ्करित शङ्कर मानसेभ्यः तेभ्यो नमोऽस्तु तव वीक्षण विभ्रमेभ्यः अल्पीय एव नवमुत्पलम् अम्बहीना मीनस्य वा सरणिः अम्बुरुहां च किं वा दूरे मृगीदृक् असमञ्जसमञ्जनम् च कामाक्षि वीक्षणरुचौ तव तर्कयामः मिश्रीभवद्गरलपङ्किल शङ्करोरः सीमाङ्गणे किमपि रिङ्खणम् आदधानः हेलावधूतललित श्रवणोत्पलोऽसौ कामाक्षि बाल इव राजति ते कटाक्षः प्रौढीकरोति विदुषाम् नवसूक्तिधाटी चूताटवीषु बुधकोकिललाल्यमानम् माध्वीरसम् परिमळम् च निरर्गळम् ते कामाक्षि वीक्षणविलास वसन्तलक्ष्मीः कूलम् कषम् वितनुते करुणाम्बुवर्षी सारस्वतम् सुकृतिनः सुलभम् प्रवाहम् तुच्छीकरोति यमुनाम्बुतरङ्गभङ्गीम् कामाक्षि किम् तव कटाक्षमहाम्बुवाहः जागर्ति देवि करुणाशुकसुन्दरी ते ताटङ्करत्नरुचिदाडिमखण्डशोणे कामाक्षि निर्भरकटाक्ष मरीचिपुञ्ज माहेन्द्र नीलमणि पञ्जरमध्यभागे कामाक्षि सत्कुवलयस्य सगोत्रभावात् आक्रामति श्रुतिम् असौ तव दृष्टिपातः किं च स्फुटम् कुटिलताम् प्रकटीकरोति भ्रुवल्लरी परिचितस्य फलम् किमेतत् एषा तवाक्षि सुषमा विषमायुधस्य नारा च वर्षलहरी नगराजकन्ये शङ्के करोति शतधा हृदि धैर्यमुद्राम् श्रीकामकोटि यदसौ शिशिरांशुमौलेः बाणेन पुष्पधनुषः परिकल्प्यमानत्राणेन भक्तमनसाम् करुणाकरेण कोणेन कोमलदृशस्तव कामकोटि शोणेन शोषय शिवे मम शोकसिन्धुम्
मारद्रुहा मुकुटसीमनि लाल्यमाने मन्दाकिनी पयसि ते कुटिलम् चरिष्णुः कामाक्षि कोपरभसाद्बलमानमीन सन्देहमङ्कुरयति क्षणम् अक्षिपातः कामाक्षि संवलितमौक्तिककुण्डलांशु चञ्चत्सितः श्रवण चामर चातुरीकः स्तम्भे निरन्तरम् अपाङ्गमये भवत्या बन्धश्च कास्ति मकरध्वजमत्तहस्ति यावत् कटाक्षरजनी समयागमस्ते कामाक्षि तावत् अचिरान्नमताम् नराणाम् आविर्भवत्यमृतदीधिति बिम्बमम्ब संविन्मयम् हृदयपूर्वगिरीन्द्रशृङ्गे कामाक्षि कल्पविडपीव भवत्कटाक्षः दित्सुः समस्तविभवम् नमताम् नराणाम् भृङ्गस्य नीलनलिनस्य च कान्तिसम्पत् सर्वस्वमेव हरतीति परम् विचित्रम् अत्यन्तशीतलम् अनर्गलकर्मपाक काकोलहारि सुलभम् सुमनोभिरेतत् पीयूषमेव तव वीक्षणम् अम्ब किम् तु कामाक्षि नीलमिदमित्ययमेव भेदः अज्ञातभक्तिरसम् अप्रसरद्विवेकम् अत्यन्तगर्वम् अनधीतसमस्तशास्त्रम् अप्राप्तसत्यम् असमीपगतम् च मुक्तेः कामाक्षि मामवतु ते करुणाकटाक्षः पातेन लोचनरुचेः तव कामकोटि पोतेन पातकपयोधि भयातुराणाम् पूतेन तेन नवकाञ्चन कुण्डलांशु वीतेन शीतलय भूतर कन्यके इति श्रीमूककवि सार्वभौमकृतौ पञ्चशत्याम् कटाक्षशतकम् सम्पूर्णम्।